सर्वाणि दन्तांसि प्राणशक्तिः परादेवता भ्रां बीजं ह्रीं शक्तिः क्रों केवलं श्रीवराल आञ्जनेय स्वामी देवता संपूर्ण अनुग्रह बल प्रसाद सिद्ध्यर्थे जपे विनियोगः रामकृष्णाभ्यां नमः भक्तदेभ्यां नमः मध्यमाभ्यां नमः ग्रेमनामिकाभ्यां नमः गरिष्ठिकाभ्यां नमः गणगणभ्यां नमः हृदयाय नमः श्री विष्णवे स्वाहा भौमिकाय वषडा ह्रीं नवजाय ह्रों नेत्रत्रयाय औषडा सहस्राय वडो भवस्त्रोमतिदिग्बन्धः ध्यानं रक्ताम्बोधिस्तमोतोल्लसचरण सरोजाधिरूढाकराब्धीः पाशङ्गो दण्डविक्षोद्भवनिगरमप्यङ्कुशं वन्दमानान् बिभ्राणा सृक्कबालं कृतपीनरक्षोरुहाढ्या देवी बालार्कवर्णा सुखकरी प्राणशक्तिः पराणः ह्रां ह्रीं ह्रों ग्रं यं रं लं वं शं सं हंसः सोऽहं सोऽहं हंसः अस्य श्री वराल आञ्जनेय स्वामी देवता प्राणः मम प्राणः आञ्जनेय स्वामी देवता जीवः मम जीवः निर्वाघ्राणैः उच्छ्वासनिश्वासरूपेण बहिरागत्य अस्मिन् कलशे प्रसीद स्वामिनि पूजतु అందరికీ స్వాగతం జనక కుశలం పితుః స్వాగతమస్తు యావత్ పూజా